मंत्रक्षणपरात्परम् अचेतरस्वयं स्वस्मिन् देवदेव जगन्नाथ पुण्यश्रवण कीर्तना सप्ताह श्रवणं देवा सफलं कुरु सर्वदा संसार सागरे मग्नं दीनं मां करुणानिधे कर्मग्राह गृहीतांगं मामुद्धर भवार्णवात् श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यः दासोऽहं तव केशव शुकरूप प्रबोधज्ञा सर्वशास्त्रविशारदा एतत्कथा प्रकाशेन परज्ञानं यपोहये जन्माद्यस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्मकृताय आदिकवये समप्रिय सुहृद्ब्रह्मन् भूतानां भगवान् स्वयं इन्द्रस्यार्ते कथं दैत्यान् अवधीत्विषमो यथा नैस्यस्यार्तसुरगणैः साक्षात् निःश्रेयसात्मनः नैवासुरेभ्यो विद्वेषो नोद्वेगश्च अगुणस्य हि इति नः सुमहाभाग नारायणगुणान् प्रति संशयस्तु महान् जातः तद्भवान् चित्तुमर्हति श्रीशुकोवाच साधुपृष्टं महाराज हरेश्चरितमद्भुतं यद्भागवतमाहात्म्यं भगवद्भक्तिवर्धनं गीयते परमं पुण्यं ऋषिभिः नारदादिभिः नत्वा कृष्णाय मुनये कथयिष्ये हरेः कथां निर्गुणोऽपि ह्यजो व्यक्तो भगवान् प्रकृतिर्परः स्वमायागुणमाविश्य वाद्यबाधगतां गतः सत्त्वं रजस्तमैति प्रकृतिर्नात्मनो गुणाः न तेषां युगपत्राजन्ये रास उल्लास एव वा जयकाले तु सत्त्वस्य देवर्षीन् रजसो सुरान् तमसो यक्षरक्षांसि तत्कालानुगुणो भवति ज्योतिरादिवा भाति सङ्घातान्न विविच्यते विदन्ति आत्मानमात्मस्थं मथित्वा कवयो ततः यदा सचक्षुः पुरात्मनः परो रजसृजत्येष पृथक् स्वमायया सत्त्वं विचित्रासुरिरं सुरीश्वरः सैष्यमाणस्तमैरयत्यसौ कालं चलन्तं सृजतीशाश्रयं प्रधानपुंभ्यां नरदेव सत्यकृति एष राजन्नपि कालैषिता सत्त्वं सुरानीकमिवैधयत्यतः तत्प्रत्यनीकान् सुरप्रियः रजस्तमस्कान् प्रमिनोति गुरुश्रमाः अत्रैवोदाहृतः पूर्वम् इतिहाससुरर्षिणा प्रीत्या महाकतो राजन्ने पृच्छते अजातशत्रवे दृष्ट्वा महाद्भुतं राजा राजसूये महाक्रतौ वासुदेवे भगवती सायुज्यं चेदि भूभुजः तत्रासीनं सुरर्षिं राजा पाण्डुसुतक्रतौ पप्रच्छ विस्मितमनाः मुनीनां शृण्वतामिदं युधिष्ठिर उवाच अहो अत्यद्भुतं ह्येतत् दुर्लभ एकान्तिनामपि वासुदेवे परे तत्त्वे प्राप्तिश्चैत्यस्य विद्विषा एतद्वेष्टमिच्छामः सर्व एव वयं मुने भगवन्निन्दया वेनः विजयस्तमसि पातितः तमघोषसुतः पापः आरभ्य कलभाषणाति सम्प्रत्यमर्षि गोविन्दे तन्तवक्त्रश्च दुर्मतिः शपथोः असकृद्विष्णुं यद्ब्रह्म परमव्ययं क्षित्रो न जातो जिह्वायां नान्धं विविशतुस्तमः कथं तस्मिन् भगवति दुरवग्राहधामनि पश्यतां सर्वलोकानां लयमीयतुः अञ्जसा एतद्भ्राम्यति मे बुद्धिः दीपार्चिरिव वायुना ब्रूहि एतदद्भुततमं भगवान् तत्र कारणं श्रीशुकोवाच राज्ञस्तद्वच आकर्ण्ये नारदो भगवान् ऋषिः तुष्टप्राहतमाभाष्ये शृण्वत्याः तत्सदः कथाः नारदोवाच
निन्दनस्तव सत्कारण्यकारात्वं कलेवरं प्रधानपरयोराजन् अविवेकेन कल्पितं हिंसा तदभिमानेन दण्डपारुष्ययोर्यथा वैषम्यमिह भूतानाम् अमाहमिति पार्थिवे यन्निबद्धोऽभिमानोऽयं तद्वदात् प्राणिनां वदः तथा न यस्य कैवल्याति अभिमानो अखिलात्मनः परस्य तमकर्तुर्हि हिंसाखेनास्य कल्प्यते तस्मात् वेदानुबन्धेन निर्वैरेण भयेन वा स्नेहात् कामेन वा युञ्जाति कथञ्चिन्नेक्षते पृथक् यथा वैरानुबन्धेन मत्यस्तन्मयतामियाति न तथा भक्तियोगेन इति मे निश्चितामतिः कीटपेशस्कृतारुद्धः कुड्यायां तमनुस्मरन् संरम्भभययोगेन विन्दते तत्स्वरूपताम् एवं कृष्णे भगवति मायामनुजे ईश्वरे वैरेण पूतपप्मानः तमापुः अनुचिन्तया कामात् द्वेषात् भयात् स्नेहात् यथा भक्त्या ईश्वरे मनः आवेश्ये तदघं हित्वा भगवस्तद्गतिं गताः कुप्यः कामात् भयात् कंसः द्वेषाच्चैद्यादयो नृपाः सम्बन्धात् कृष्णयः स्नेहात् यूयं भक्त्या वयं विभो कथमोऽपि न वेन स्यात् पञ्चानां पुरुषं प्रति तस्मात् केनापि उपायेन मनः कृष्णे निवेशयेत् मातुष्वसेयो वैश्चर्यः दन्तवक्त्रश्च पाण्डवा पार्षदप्रवरो विष्णोः विप्रशापात् पदाच्युतौ युधिष्ठिरोवाच कीदृशः कस्य वा शापः हरिदासाभिमर्शनः अश्रद्धेयैवा भाति हरेरेकान्तिनां भवः देहेन्द्रियासुहीनानां वैकुण्ठपुरवासिनां देहसम्बन्धसम्बद्धम् एतदाख्यातुमर्हसि नारद उवाच एकदा ब्रह्मणः पुत्रा विष्णोर्लोकं यदुच्चया सरन्दनादयो जग्मुः चरन्तु भुवनत्रयं पञ्चषड्डायनार्भावाः पूर्वेषामपि पूर्वजाः निपासतशिशून्मत्वा तास्तौ तान् प्रत्यषेदताम् अशबन्ने कुपिता एवं युवां वासं न चार्गतः रजस्तमभ्यां मृगिते पादमूले मधुद्विषः पापिष्ठामासुरीं योनिं बालिशो यातम् आशु अतः एवं सप्तौ स्वभवनात् पतन्तौ तैः कृपाळुभिः प्रोक्तौ पुनर्जन्मभिर्वा त्रिभिर्लोकाय कल्पताम् यज्ञातीतौ द्वितीये पुत्रौ दैत्यदानववन्दितौ हिरण्यकशिपुज्येष्ठः हिरण्याक्षो अनुजस्ततः हतो हिरण्यकशिपुः हरिणा सिंहरूपिणा हिरण्याक्षो धरोद्धारे बिभ्रता सौकरं वपुः हिरण्यकशिपुः पुत्रं प्रह्लादं केशवप्रियं श्रीगांसुरकरोत् नानायातनामृत्युहेतवे सर्वभूतात्मभूतं तं प्रशान्तं समदर्शनं भगवत्तेजसा स्पृष्टं नाशक्नोति हन्तुमुद्यमैः ततस्थौ राक्षसौ जातौ केशिन्यां विश्रवस्तुतौ रावणः कुम्भकर्णश्च सर्वलोकोपतापनौ तत्रापि राघवो भूत्वा निघनति शापमुक्तैः रामवीर्यं श्रोष्यसि त्वं मार्कण्डेयमुखात् प्रभो तावेव क्षत्रियौ जातौ मातृश्वस्त्रात्मजौ तवे अधुना शापनिर्मुक्तौ कृष्णचक्रहतां वसौ वैरानुबन्धतीव्रेण ध्यानेन अच्युतसात्मतां नीतौ पुनर्हरेः पार्श्वं जग्मतुः विष्णुपार्षदौ दुष्करवाच विद्वेषो दयिते पुत्रे कथमासीन् महात्मनि ब्रूहि मे भगवन् येन प्रह्लादस्य अच्युतात्मता इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादचरितोपक्रमे प्रथमोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः अधिकार महासत्त्वो लोकेऽस्मिन् गुरुत्तमं वैराग्यं परिदोषं च प्राप्ताय शिक्षया
Pranan
वर्यो वरुणो दिवङ्गमं चक्षुर्गं श्रोत्रमन्त्रमुपजातामस्मैरमानाय वर्यो धर्मासुषोजमयोनिन्द्रं प्रजान्द्रं जातामस्मैरमानाय वर्यो दस्तप्रजामस्मै दैवस्ते जातामस्मैरमानाय वर्यो संगिरसान्तमोदातव्यत्वज्ञाने कर्मे कपालान्नपरिन्वन्दिरेशः ओष्णसान्विप्रदयिन्द्रवायो विमुञ्चताम् समोगांसमागो अद्विरक्पदसमोषदयोरसेन सकं रेवतेर्जगते मधुमदे अग्निमीळ पुरोहितं यज्ञस्य देववृत्तिजं होतारं रत्नधातमम् अग्निः पूर्वेभिर्षिभिरीड्यो नूतानैरुता स देवां एह वक्षति अग्निना रयिमश्नवत्पोषामेव दिवे दीवे यशसं वीरवत्तमम् अग्नेयै यज्ञमध्वरं विश्वतः परिभूरसि स यद्देवेषु गच्छति अग्निर्होता कविक्रतुः सत्यश्चित्रश्रवस्तमः देवो देवेभिरागमत् यदङ्गदासुषे त्वमग्ने भद्रं कारयिष्यसि तवेत्तत्सत्यमङ्गिरः उपत्वाग्ने दिवे दिवे दोषावस्तर्भिजा वयं नमो भरन्तयेमासि राजन्तमध्वराणां गोपावृतस्य दीदीभिं वर्धमानं स्वेदमे सनस्पिते वासूनवेग्ने सूपाजनो भव स च स्वानस्वस्तजे वाजवाजाहिदर्शत गायत्रणोर्चन्त्यर्कमर्किणाः ब्रह्माणस्त्वा शतक्रत उद्वंसमीगजेमिरे यत्सानोः सानुमारुहद्भूर्यस्पष्टकत्वं तदिन्द्रो अर्थं चेतति यूथेन वृष्टिरेजति युक्ष्वाहि केशिना हरीवृषाणा कक्ष्यप्रा अथा नयन्द्रसोमुपा गिरामुपश्रुतिं चरा ये स्तोमाम् अभिस्वराभिगृणीह्यारूप ब्रह्म च नो वसोसचेन्द्र यज्ञं च वर्धया उक्थमिन्द्रायशं स्यं वर्धानं बुरुनिश्चिधे शक्रो यथा सुतेषु नो रारटत्सख्येषु च तमित्सखित्वजीमहे तं राजेतं सुवीर्ये स शक्रौतनः शकदिन्द्रो वसुदजमानः सुविवृतं सुनिरजमिन्द्रत्वादातमिद्यशाः गवामपव्रजं रथिगृणश्वराधो अद्रिवः महित्वा रोदासी उभैर्घायमानमिन्वातः जेषस्पर्वतीरपस्सङ्गा अस्मभ्यं धूनिः आश्रुत्कर्णश्रुधिः वन्नोचिद्दधिष्व मे गिराः इन्द्रस्तोमामिमं मम कृष्वायुजश्चिदन्तारं विद्माहित्वा वृषन्तमं वाजेषु हवनश्रुतं वृषन्तमस्य होमः ऊतिं सहस्रसातमाम् आतूना इन्द्रकौशिकमन्तसा नः सुतं पीब नव्यमाजुः प्रसूतीतकृधी सहस्रसां ऋषिम् परित्वा गिर्वणो गिरा इमा भवन्तु विश्वताः वृद्धाजुमनवृद्धाजो जुष्टाः भवन्तु जुष्टायः इन्द्रं विश्वाः अभिवृधन् समुद्रव्या च सङ्गिराः रथितामं रथीनां वाजानां सर्पतिं पतिं सख्येता इन्द्रवाजिनो माभेमशपशस्पते त्वामभिप्रणो नुमोजेता रमपराजितं पूर्वीरिन्द्रस्य रातजो न विदस्यन्त्योतजाः यदि वाजस्य गोमातस्तो द्रभ्यो मंहाते मघं पुरां भिन्दुर्युवा कविरमीतौजा अजायत इन्द्रो विश्वस्य कर्माणो धर्ता वज्रीपूरुष्टुतः त्वं बलस्य गोमतोपावरद्रिवो बिलं त्वां देवा अभिभ्युषस्तुज्यमाना स आविशुः तवाहं शूररातिभिः प्रत्याजं सिन्धूमावदन् उपातिष्ठन्त निर्वणो विदुष्टे तस्य कारवाः
मायाभीरिन्द्रमाजिनं त्वं शुष्णमवातिरः विदुष्टे तस्य मेधीरास्तेषां श्रवांस्युक्तीर इन्द्रमीशा नमोजसाभिस्तोमा अनूषत सहस्रं यस्य रातजा उत वासन्ति भूजासीः अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निं हवीमभिः सदा हवन्त विष्पतिं हव्यवाहं पुरुप्रियम् अग्ने देवान् इहावाह जज्ञानो वृत्तबर्हिषे असि होताद ईव्याः तान् ओषतो विबोधजयदग्ने यासि दूत्यं देवैरासत्सि बर्हिषि घृता आहवनदीदिवः प्रतिस्मर्शातोतः अग्ने त्वं रक्षस्विनाः अग्निनाग्निः समिध्यते कविर्गृहपातिर्युवाः हव्यवाज्जुह्वा अस्यः कविमग्निमुपस्तु हि सत्यधर्मानमध्वरे देवमामीव चातानं यस्त्वामग्ने हविष्पातिर्दूतं देव स पर्यति तस्य स्म प्रापिता भाव यो अग्निं देववीतये हविष्मां आविवासति तस्मै पावकमृळय स नः पावकदी दिवोऽग्ने देवान् इहावाह उपायज्ञं हविश्चानः स नस्तवा न आभरदायत्रेण न वीयसा प्रयं वीरवातीविषम् अग्ने शुक्रेण शोचिषा विश्वाभिर्देवहूतिभिः इमं स्तोमञ्जुषस्वनः सुसामिद्धो न आवाह। कृष्णावतार श्रीशुकोवाच अथ सर्वगुणोपेतः कालं परमशोभनः यर्ह्येवे अजनजन्मर्क्षं शान्तक्षग्रहतारकं विषप्रसेदुः गगनं निर्मलोडुगणोदयं मही मङ्गलभुविष्टपुरग्रामं मृदाकरा नद्यः प्रसन्नसलिलाः सदा जनदुःखश्रियः द्विजादिकुलसन्नाथस्तपकावनराजयः भवौ वायुसुखस्पर्शः पुण्यगन्धवः शुचिः अग्नयश्च द्विजातीनां शान्तास्तत्र समिन्धते मनांस्यासन् प्रसन्नानि साधूनामसुरद्रुहां जायमाने अजने तस्मिन्ने नेदुर्दुन्दुभयूदिवि जगुः किन्नरगन्धर्वाः पुष्टुभुः सिद्धचारणाः विद्याधर्यश्च न ऋतुः अप्सरोभिः समं तदा मुमुचुः मुनयो देवाः सुमनांसि मुदान्विताः मन्दं मन्दं जलधराः जगज्जुरनुसागरन् निशीते तमउद्भूते जायमाने जनार्दने देवक्यां देवरूपिण्यां विष्णुः सर्वगुहाशयः आविरासीद् यथा प्राच्यान् ऋषीन्द्रिव पुष्कलः निशीते तमउद्भूते जायमाने जनार्दने देवक्यां देवरूपिण्यां विष्णुः सर्वगुहाशयः आविरासीद् यथा प्राच्यान् ऋषीन्द्रिव पुष्कलः तमद्भुतं बालकमम्बुजेक्षणं चतुर्भुजं शङ्खगदार्युधायुधं श्रीवत्सलक्ष्मं दरशोभिकौस्तुभं पीताम्बरं सान्द्रपयोदसौभगं महार्घवैदूर्यकिरीटकुण्डलद्विषा परिष्वक्तसहस्रकुन्तलम् उद्दामकाञ्चङ्गतकङ्कणादिभिः विरोचमानं वसुदेवैक्षसे स विस्मयोद्फुल्लविरोचनो हरिं सुतं विलोक्ये आनकदुन्दुभिस्तदा कृष्णावतारोत्सवसम्भ्रमोस्पृशन्ने मुदाद्विजेभ्यो अयुतमाप्लुतोगमाम् अथैनमस्तौदवदार्यपूरुषं परं नताङ्गः कृतदीः कृताञ्जलिः स्वरोचिषा भारत सूतिकागृहं विरोचयन्तं गतभिः प्रभावमिति वसुदेवोवाच विदितोऽसि भवान् साक्षात् पुरुषप्रकृतेः परः केवलानुभवानन्दस्वरूपः सर्वबुद्धिदुःखिः स एव स्वप्रकृत्येन सृष्ट्वाग्रे त्रिगुणात्मकं तदनुत्वं ह्यः प्रविष्टैव भाव्यसि यथेनि अधिकृता भावाः तथा विकृतैस्तः नानाविराजं जनयन्ति तन्निपत्ये समुत्पाद्ये दृश्यन्ते अनुगतायुवे प्रागेव विद्यमानत्वातेन तेषामिह सम्भवः एवं भवान् बुद्ध्यग्नेयलक्षणैः प्राह्यैर्गुणैः सन्नपि तद्गुणाग्रहः अनावृतत्वात् बहिरन्तरं न ते सर्वस्य सर्वात्मनात्मवस्तुनः यात्मनो दृश्यगुणेषु सन्निति
यवस्यते स्वव्यतिरेकतो बुधः दिनानुवादं न च तन्मनीषितं सम्यक् गतश्चक्तमुपादतत्त्वमान् तत्तोऽस्त्रिजन्मस्थितिसंयमान् विभो वदन्त्यनीहादगुणादविक्रियादि स ईश्वरे ब्रह्मणिनो विरुध्यते तदाश्रयत्वादुपचर्यते गुणैः सत्त्वं त्रिलोकस्थितये स्वमायया विकर्षि शुक्लं खलु वर्णमात्मनः सर्गाय रक्तं रजसोपबृंहितं कृष्णं च वर्णं तमसा जनन्ते त्वमस्य लोकस्य विभोरिरक्षिषुः गृहे अवतीर्णोऽसि ममे अखिलेश्वर राजन्यसंज्ञे असुरकोटियूतवैः निर्युज्यमानानि गरिष्यसे चमूः अहं तु असभ्यः तव जन्म नो गृहे श्रुत्वा अग्रजांस्ते न्यवदीश्वरेश्वर सदेवदारं पुरुषैः समर्पितं श्रुत्वा अधुनैव अभिसरति उदायुधः श्रीशुकोवाचे अथैनमात्मजं वीक्ष्य महापुरुषलक्षणं देवकी तमुपाधावति कंसात् भीता शुचिस्मिता देवक्युवाच रूपं यत्तत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिः निर्गुणं निर्विकारं सत्तामात्रं निर्विशेषं निरीहं सत्त्वं साक्षात् विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसानि आभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुः चेष्टते येन विश्वं निमेषानिर्वत्सरान्तो महीयान् तं त्वेषानं क्षेमधाम प्रपद्ये पर्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नात्यगच्छति त्वत्पादाब्जं प्राप्य यदृच्छयाद्ये स्वस्तस्येते मृत्युरस्मादुपैति तत्त्वं घोरादुग्रसेनात्मजान्नः त्राहि ग्रस्तान् भृत्यवित्रासः असि रूपं चेदं पौरुषं ध्यानदिष्ण्यं मा प्रत्यक्षं मांसदृशां कृशिष्टाः जन्मते मय्यसौ पापो मा विद्यान् मधुसूदना समुद्विजे भवद्देतोः कंसावकमितीरतीः उपसंहर विश्वात्मन्ने अदो रूपमलौकिकं शङ्खचक्रगदा पद्मश्रियाजुष्टं चतुर्भुजं विश्वं यदेतत् स्वतनौ निशान्ते यथावकाशं पुरुषः परो भवान् निवर्तिसोऽयं मम गर्भगो भूति अहो नृलोकस्य विडम्बनं हितति श्रीभगवानुवाचे त्वमेव पूर्वसर्गे भूः पुष्टिस्वायम्भुवे सति तदायं सुतपानामे प्रजापति न कल्मषः युवां वै ब्रह्मणादिष्टौ प्रजासर्गे यदा ततः सन्नियम्ये इन्द्रियग्रामं ते पाते परं तपः वर्षवाता तपहिमकर्मकालगुणाननु सखमानो श्वासरोधविनिर्धूतमनोमलो शीर्णपर्णानिलाहाररूपशान्तेन चेतसा भक्तः कामाभिप्सन्तौ मदाराधनमीहतु एवं वां तप्यतुः तीव्रं तपः परमदुष्करं दिव्यवर्षसहस्राणि द्वादशेयुर्मदात्मनो तदा वां परिदुष्टोऽहं नमुना वपुषा अनघे तपसा श्रद्धया नित्यं भक्त्या च प्रतिभावितः प्रादुरासं वरदराट् इवयोः कामदित्सया प्रियताम्बर इत्युक्ते मादृशो वां कृतसुतः अजुष्टग्राम्यविषयौ अनपत्यौ च तं प्रति नवव्राते अपवर्गं मे मोहितौ मम मायया कते मयि युवां लब्ध्वा परं मत्सदृशं ग्राम्यान् भोगान् पुञ्जातां युवां प्राप्तमवतौ अदृष्ट्वा अन्यतमं लोके शील उदाரிய குணை சமம் அவனுக்கு கிடைக்காதவன் பகவானுக்கு கிடைக்காது என்ன அவனுக்கு சமமான ஒரு புத்திரனை கேட்டானா அது கிடைக்கலையா அதனால அவனே பிறந்தான் அதிஷ்டான்யதமம் லோகே शील उदाரிய குணை சமம் அகம் சுதோ வாமவம் புஷ்டிகத்வைதிஷ்யுதா தயோர்வாம் புனரேவாகம் அதித்யாமாச கஷ்யபாதி உபேந்திர இதி விக்யாதः வாமனத்வச்ச வாமனः முதல் அவதாரம் புஷ்டிகத்வம் இரண்டாவது அவதாரம் வாமன் மூணாவது அவதாரம் கிருஷ்ணன் तृतीयेऽस्मिन् भवेहं वै तेनैव वपुषातमां गातो भूयस्तयोरेव सत्यं मे व्याहृतं सति एतद्वां दर्शितं रूपं प्राग्जन्मस्मरणाय मे अन्यथा मद्धवं ज्ञानम् अत्यलिङ्गेन दायति युवां मां पुत्रभावेन ब्रह्मभावेन च असकृति चिन्तयन्तौ तस्मेहो यास्येते मद्गतिं परां श्रीशुकोवाचे इत्युक्त्वासीत् हरिस्तूष्णीं भगवानात्ममायया पित्रोः सम्पश्यतो सद्यो बभूव प्रागतस्य जुगु ततश्च शौरिः भगवत्प्रचोदितः सुतं समादाय ससूतिकागृहात्
यदा बहिर्गन्तुमीश तर्ह्यजा या योगमाया जनिनन्दजायया तया कृतप्रत्यय सर्ववृत्तिषु वास्तेषु कौरेष्वपि सायितेष्वते त्वारस्तु सर्वात् पिहिता दुरत्यया बृहत्कपाटाय सकीलशृङ्करैः ता कृष्णवाही वसुदेव आगते स्वयं यवर्यन्ते यथा तमो रवेः पवर्षपर्जन्यवपांशुगर्जितः शेषोन्वदात् वारिनिवारयन् फणैः मदो निवर्षति असकृत् यमानुजा गम्भीरतो यौघजमुर्मिपेनिला भयानकावर्तशताकुलानवि मार्गं ददौ सिन्धुरिवश्यप्रतिः गन्धव्यजं शौरिरुपेत्ये तत्र तान् गोपान् प्रसुप्तान् उपलभ्य निद्रया सुतं यशोदाशयनी निधाये तत्सुतानुपादाये पुनर्गृहानगाति एवक्याशयनेन्यस्य वसुदेवो तदारिकां प्रतिमुच्य परोर्लोकम् आस्ते पूर्वपदावृतः यशोदानन्दपत्नी च जातं परमबुध्यते न तल्लिङ्गं परिश्रान्ता निद्रया भगतस्मृतिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कृष्णजन्मनि तृतीयोऽध्यायः। श्रीहरे नमः श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। देवा जय जय भागवत जय जय राधा कृष्ण स्वरूप जय जय भागवत देवा जय जय भागवत। पटुतर मरुभूमौ चरतां पति पति परिपततां प्रतिपदललितं तां त्यक्त्वा परमसुखं कुतः देवा जय जय भागवत। परमपदे भगवान् भक्त परिपालन गुणवान् कमलभवाय कृपया त्वां निज कमलमुखेन ददौ देवा जय जय भागवत। नव नव रसभरितं दिव्यं नारायणमुखगलितं नलिनासन देव प्रददौ नारद मुनैः त्वां देवा जय जय भागवत। आरुह्याखिल शास्त्रं भगवान् अनवप्य मनःशान्तिम् आस्वाद्यातुलरसं ते शाश्वतमानन्दमापवरम् देवा जय जय भागवत। निगमान्ततरोर्गलितं मधुरं निरवद्यपदलसितं निर्गुणनिष्ठोऽपि श्रीशुको नित्यं पिबति त्वां देवा जय जय भागवत। कलिमलहरणं त्वां श्रुत्वा कैवल्यसुखप्रदम् कृष्णप्रेमनिमग्नो राजा कृष्णपदानुगमाव देवा जय जय भागवत।